नमस्काराः। आरम्भः। वन्देतं मदवारणीन्द्रवदनं मद्भागधेया कृतिं शुण्डादण्डसुमां मायान्तर्यामयान् विद्राव्यप्रणतप्रसन्नहृदयो योऽनुक्त एव स्वयं रक्षत्यन्वहमात्मनोति विरुदं वैद्येशपुत्राभिधम्। ह्यः वयम् अस्य प्रथमश्लोकतः एकवारं पठितवन्तः। अद्य ततः अद्यतनीये पाठे प्रविशामः। त्रिष्टुप् स्यादिन्द्रवज्रा यदि तौ च गौगः गोष्ठे गिरिं सव्यकरेण धृत्वा रुष्टेन्द्रवज्राहति मुष्टवृष्टौ मुक्तवृष्टौ योगोकुलं गोपकुलं च सुस्थं चक्रे सनो रक्षतु चक्रपाणिः। उपेन्द्रवज्रा जतजास्ततो गौ स्मरातुरां दैवतवैद्यहृत्य त्वदङ्गसङ्गामृतमात्रसाध्यां निवृत्तबाधां पुरुषेण राधाम् उपेन्द्रवज्रादपि दारुणोऽसि अनन्तरोदीरितलक्ष्मभाजौ पादौ यदीया उपजातयस्ताः प्रत्यर्थिभूतामपि तां समाधेः शुश्रूषमाणां गिरिशोऽनुमेने विकारहेतौ सति विक्रियन्ते येषां न चेतांसि तयेव धीराः। न जलैर्गदिता सुमुखी तरणिसुता तटकुञ्जगृहे वदन विधुस्मितदीधितिभिः तिमिरमुदस्य मुखं सुमुखी हरिमवलोक्य चुचुम्बचिरम् दोधकवृत्तमिदं भभभाद्गौ दोधकमर्थविरोधकमुग्रं स्त्रीचपलं युधिकातरचित्तं स्वार्थपरं मतिहीनममात्यं मुञ्चति यः नृपतिः स सुखी स्यात् शालिन्युक्तां तौ तगौ गोब्धिलोकैः एकं शास्त्रं देवकी पुत्र एको देवो देवकी पुत्र एव एको मन्त्रस्तस्य नामानि यानि कर्माप्येकं तस्य देवस्य सेवा वातोर्मीयं कथितां भौतगौगः यात्युत्सेकं सपदि प्राप्य किञ्चित् स्याद्वा यस्याश्चपला चित्तवृत्तिः या दीर्घाङ्गी स्फुटशब्दाट्टहासा त्याज्या सा स्त्री द्रुतवातोर्मिमाला बाणरसैः स्याद्भतनगगैः श्रीः शोभनवर्णा सुविशदजातिः सुक्रमराजद्गुरुलघुयुक्ता सद्यतिरम्यां बुधहृदि छन्दो मौक्तिकमाला विलसति हृद्या भ्रमरविलसितं मुग्धेमानं परिहर न चिरात् तारुण्यन्ते सफलयतु हरिः फुल्लावल्ली भ्रमरविलसिता भावे शोभां किमुताम् रानराविह रथोद्धतलघौ चिन्तया हरिमेव सन्ततं मन्द हसिताननाम्बुजं नन्दगोपतनयं परात्परं नारदादिमुनिवृन्दवन्दितम् स्वागते तिरनभाद्गुरुयुग्मं रत्नभङ्गविमलैर्गुणतुङ्गैरर्थिनामभिमतार्पणसक्तैः स्वागताभिमुखनम्रशिरस्कैर्जीव्यते जगति साधुभिरेव ननसगुरु वैभवकारीयो नरपतिरतिधनलुब्धात्मा ध्रुवमिह निपतति पापोऽसौ फलमिह पवनः तं वृन्तात् नरलगुरुभिश्च भद्रिका
सकल दुरित नाशकारिणी मदभिलषित कामपूरिणी भगवति तव मूर्तिरेकिका मम मनसि सदास्तु भद्रिका श्येनिकारजौरलौगुर्यदा क्रूरदृष्टिरायताग्रनासिका चञ्चला कठोर तीक्ष्णनादिनी युद्धकाङ्क्षिणी सदा मिषप्रिया श्येनिकेव सा विगर्हितानना. If others are feeling the same way, please let me know. कृपया सूचयन्तु. धन्यवादाः. Closer to the model now. I think it should be okay because the signal is good. We will continue. Video is lagging behind audio. Kshamyatam. I do not know why. Maybe because it is raining heavily here. I think it should be clear in some time. Upasthitamidam jissautadgakarau जगज्जननि विद्वच्चित्त संस्थे समग्र जडता नाशैकलक्षे सनाथय तव द्वारस्य मध्ये उपस्थितमपाङ्गालोकनेन अथ जगति चन्द्रवर्त्मनि गदन्तिरनभसैः चन्द्रवर्त्म विहितं घनतिमिरैराजवर्त्मरहितं जनगमनैः दृष्टवर्त्म तदलङ्कुरु सरसे कुञ्जवर्त्मनि हरिस्तव कुतुकी जतौ तु वंशस्थमुदीरितं जरौ व्रजन्ति ते मूढधियः पराभवं भवन्ति मायाविषु ये न मायिनः प्रविश्य हि घ्नन्ति शठास्तथा विधान संवृताङ्गान्निशिता इवेशवः स्यादिन्द्रवंशा ततजैरसंयुतैः कुर्वीतयो देव गुरुद्विजन्मनामुर्वी पतिः पालनमर्थलिप्सया तस्येन्द्रवंशेऽपि गृहीत जन्मनः सञ्जायते श्रीः प्रतिकूलवर्तिनी इह तोटकमम्बुधिसैः प्रथितम् भव एव भवानिति मे नितरां समजायत चेतसि कौतुकिता मम वारय मोहमहाजलधिं भव शङ्कर देशिक मे शरणम् द्रुतविलम्बितमाहनभौ नरौ निगमकल्पतरोर्गलितं फलम् शुकमुखादमृतद्रव संयुतं पिबत भागवतं रसमालयं मुहुरहो रसिका भुवि भावुकाः मुनिशरविरतिर्नौम्यौ पुटोऽयम् न विचलति कथञ्चिन्यायमार्गाद्वसुनिशिथिलमुष्टिः पार्थिवो यः अमृतपुट इवासौ पुण्यकर्मा भवति जगति सेव्यः सर्वलोकैः प्रमुदितवदना भवेन्नौचरौ अतिसुरभिरभाजि पुष्पश्रियामतनुतरत एव सन्तानकः तरुणपरभृतस्वनं रागिणामतनुतरत एव सन्तानकः नयसहितौन्यौ कुसुमविचित्रा विगलतमाला कुसुमविचित्रा सचरणलाक्षावलय सुलक्षा विरचितवेषं सुरतविशेषं कथयति शय्या कुसुमविचित्रा रसैर्जसा जलोद्धतगतिः यदीयहलतो विलोक्य विपदं कलिन्दतनया जलोद्धतगतिः विलास विपिनं विवेश सहसा करोतु कुशलं हलीस जगताम्
चतुर्जगणं वद मौक्तिकदाम मया तव किञ्चिदकारि कदापि विलासिनि वाक्यमनुस्मरतोऽपि तथापि मनस्तव नाश्वसनाय व्रजामि कुतो भवतीमपहाय भुजङ्गप्रयातं भवेद्यैश्चतुर्भिः सदा बालरूपापि विघ्नाद्रिहन्त्री महादन्ति वक्त्रापि पञ्चास्य मान्या विधीन्द्रादिमृग्या गणेशाभिधामे विधत्तां श्रियं कापि कल्याणमूर्तिः रैश्चतुर्भिर्युता स्रग्विणी सम्मता इन्द्रनीलोपलेनेव या निर्मिता शातकुम्भद्रवालङ्कृता शोभते नव्यमेघच्छविः पीतवासा हरेर्मूर्तिरास्तां जयायोरसि स्रग्विणी भुवि भवेन्न भजरैः प्रियं वदा हसिततामरसनेत्रसारसा रजनिवल्लभमुखालिकुन्तला स्मितवती पतिहितैकमानसा सुकृतिनो हि दयिता प्रियं वदा त्यौ त्यौ मणिमालाच्छिन्ना गुहवक्त्रैः प्रह्वामरमौलौ रत्नोपलक्लृप्ते जातप्रतिबिम्बा शोणामणिमाला गोविन्दपदाब्जे राजीनखराणामास्तां मम चित्ते ध्वान्तं शमयन्ति धीरैरभाणि ललितातभौजरौ सास्ते पुरत्रयमतीत्यसुन्दरी गीता ततस्त्रिपुरसुन्दरी इति लोकानतीत्य ललितायतो हि सा भक्तैरभाणि ललिताभिधानतः प्रमिताक्षरा सजससैरुदिता परिशुद्धवाक्यरचनातिशयं परिषिञ्चति श्रवणयोरमृतं प्रमिताक्षरापि विपुलार्थवती कविभारती हरति मे हृदयम् ननभरसहिता महितोज्ज्वला अधिहृदयमनाहतसारसे तव पदमनुचिन्तयते हि यः भगवति ननु तस्य यशोध्वज स्फुरति च धिषणा स्फटिकोज्ज्वला पञ्चाश्वैश्छिन्ना वैश्वदेवी ममौयौ अर्चामन्येषां त्वं विहायामराणाम् अद्वैतेनैकं विष्णुमभ्यर्च्य भक्त्या तत्राशेषात्मन्यर्चिते भाविनीते भ्रातः सम्पन्नाराधना वैश्वदेवी। एतावत्पर्यन्तम् अधीतवन्तः नूतनं वृत्तम्। अद्य जलधरमाला इति प्रथमं वृत्तम्। अभ्यष्टाभिर्जलधरमालाम्भौ स्मौ अब्धि अष्टाभिः जलधरमाला भौ भौ स्मौ नाम कः क्रमः मगणः भगणः सगणः अन्ते एकः मगणः पुनः तस्मात् अस्मिन् वृत्ते प्रतिपादं द्वौ मगणौ भवतः एकः भगणः एकः सगणश्च। कुत्र यतिः भवति? अब्धिभिः नाम समुद्रैः चतुर्भिः समुद्रैः अष्टाभिः अक्षरैश्च यतिः भवति नाम चतुर्णाम् अक्षराणाम् अनन्तरं लघुविरामः पुनः पादस्य अन्ते अष्टाक्षराणाम् अनन्तरं विरामः इति अत्र विरामद्वयं भवति अस्मिन् वृत्ते। उदाहरणं पश्यामः। या भक्तानां कलिदुरितोत्तप्तानां तापच्छेदे जलधरमाला नव्यां
भव्याकारा दिनकरपुत्री कूले केलीलोला हरितनुरव्यात्सावः या भक्तानां कलिदुरितोत्तप्तानां पश्यन्तु या भक्ता सर्वगुरुः मगणः अयं भकारोऽपि गुरुः संयुक्तपरत्वात् सर्वे गुरवः नाम कलि आदिगुरुः कः भगणः नाम कलि अत्र भगणः पुनः दूरितो अन्तगुरुः भवति सः दूरितो इत्यत्र सगणः तप्तानां सर्वगुरुः अयं मगणः आदौ अन्ते च मगणद्वयं मध्ये एकः भगणः एकश्च सगणः अस्मिन् वृत्ते अत्रापि पश्यन्तु भव्याकारा दिनकरपुत्री कूले भव्याका मगणः रादीन आदिगुरुः भः करपुत्री इति अत्र संयुक्तपरत्वात् अयं पु इति पु किं भवति गुरु भवति करपुत्री इत्यत्र पु गुरुः तस्मादयम् अन्तगुरुः सः सर्वत्र अन्वयः भवत्येव कः अर्थः श्लोकस्य जलधरमाला इति वृत्तस्य नाम अत्र अस्ति श्लोके सम्यक् निबद्धं जलधरमाला हरितनुः केलीलोला हरितनुः सा वहा अव्यात् नाम वहा रक्षतु युष्मान् रक्षतु इति प्रार्थना का रक्षतु हरेः तनुः कृष्णस्य तनुः कीदृशी सा तनुः स्त्रीलिङ्गं पदं तस्मात् सर्वाण्यपि विशेषाणि स्त्रीलिङ्गे सन्ति या भक्तानां या तनुः या हरेः तनुः भक्तानां कलिदुरित उत्तप्तानां कलिजनित पापेन तप्तानां कलिदुरित तप्तानां तापच्छेदे ते सर्वे कलिजनित दुरितानि कथं सन्ति अग्निरिव सन्ति दुरितानि सर्वाण्यपि शरीरस्य दाहमुत्पादयन्ति तादृशः तापः वर्तते सर्वे तप्ताः सन्ति तादृशानां तप्तानां जनानां कलिजनित तापेन तप्तानां तापच्छेदे तापनाशार्थं या नव्या जलधरमाला जलधरः नाम मेघः एषा हरेः मूर्तिः जलधराणां समूहः नाम बहवः जलधराः एकीभूताः मालारूपेण तादृश जलधरमाला इव अस्ति कृष्णस्य तनुः तापच्छेदे अस्याः कार्यं किम् अस्याः जलधरमालायाः कार्यं किम् तापशमनार्थम् आगता एषा जलधरमाला हरितनुरूपा जलधरमाला एषा पुनः कीदृशी भव्याकारा नाम सुन्दराकारा मङ्गलाकारा दिनकरपुत्री कूले केलीलोला दिनकरपुत्री यमुना तस्याः कूले तस्याः तटे एषा तनुः किं कुर्वती दृश्यते केलीलोला विलासे लोला अस्ति क्रीडन्ती अस्ति एषा तनुः हरेः मूर्तिः सा तनुः युष्मान् पातु रक्षतु इति प्रार्थना केलीलोला हरितनुरव्यात्सावः सा तनुः तादृशी या भक्तानां कलिदुलितोत्तप्तानां तापच्छेदे जलधरमाला नव्या नूतना जलधरमाला इव अस्ति तादृशी तनुः सर्वान् रक्षतु इत्याशयः पुनः एकवारं वृत्तस्य लक्षणं पश्यामः जलधरमालां भौस्मौ नाम मगण भगण सगण मगणाः क्रमेण भवन्ति अस्मिन् वृत्ते अग्रिमः इह नवमालिका न भजयै स्यात् इह नवमालिका न भजयै स्यात्
नवमालिका इति वृत्तस्य नाम अष्टाभिः चतुर्भिः च यतिः नाम अष्ट अक्षराणाम् अनन्तरम् आदौ अष्ट अक्षराणि तेषाम् अनन्तरं ततः अष्टाक्षराणाम् अनन्तरं चतुर्णाम् अनन्तरं नाम पादस्य अन्ते यतिः भवति। किं लक्षणं नज भयैः नाम नगण जगण भगण यगणाः क्रमेण भवन्ति पादे। कथम् धवलयशोंशुकेन परिवीता सकलजनानुराग घुसृणाक्ता दृढगुणबद्धकीर्तिकुसुमौघैस्तव नवमालिकेव नृपलक्ष्मीः। धवलयशोंशुकेन परिवीता सकलजनानुराग घुसृणाक्ता दृढगुणबद्धकीर्तिकुसुमौघैस्तव नवमालिकेव नृपलक्ष्मीः। तव हे नृप इति स्वीकर्तुं शक्यते अथवा नृपलक्ष्मीः राजलक्ष्मीः तव राजलक्ष्मीः कीदृशी अस्ति इति राजलक्ष्म्याः वर्णनरूपेणापि वयं द्रष्टुं शक्नुमः। कथं प्रथमं वयं लक्षणसमन्वयं करिष्यामः ततः अर्थं पश्यामः। धवल सर्वलघुः नगणः, यशोंशु मध्यगुरुः जगणः, केनप आदिगुरुः भगणः, रिवीता आदिलघुः यः। तस्मात् न ज भ य न ज भयैः नवमालिका सर्वत्र अत्रापि पश्यन्तु। तव नवमालिकेव नृपलक्ष्मीः तव न सर्वलघुः नः वमालि मध्यगुरुः जः केव नृ आदिगुरुः भः पलक्ष्मीः आदिलघुः यगणः। सर्वत्र लक्षणम् अन्वेति। राजलक्ष्मीः कीदृशी अस्ति? धवल यशोंशुकेन परिवीता। अंशुकः, अंशुकं नाम वस्त्रम् इत्यर्थः। यशः एव वस्त्रं। कीदृशं यशो वस्त्रं? धवलं यशो वस्त्रं। धवलं नाम श्वेतवर्णं। यशोरूप वस्त्रेण परिवीता एषा एतस्याः वस्त्रं किं? यशः एव। अस्य राज्ञः कीर्तिः एव अस्याः वस्त्ररूपेण विद्यते। यशोंशुकेन परिवीता, वस्त्रेण परिवीता, सकलजन अनुराग घुसृणाक्ता। घुसृणं नाम केसरं, साफ्रन् इति उच्यते खलु, तदेव घुसृणं। घुसृणेन अक्ता नाम तत्र अक्ता स्मियर्ड इत्युच्यते आङ्ग्लभाषया। स्मियर्ड, सो इट इज अप्लाइड एव्रिवेयर इत्यर्थः। सकलजनानाम् अनुरागः एव घुसृणं तेन अक्ता, तेन सर्वाङ्गेषु घुसृण लिप्ता इत्यर्थः। घुसृणाक्ता दृढगुणबद्धकीर्तिकुसुमौघैः नवमालिका इव। नवमालिका इव सा अस्ति। कीदृशी नवमालिका? दृढगुणबद्धकीर्तिकुसुमौघैः। कीर्तिः एव कुसुमानि, कुसुमानां समूहाः सन्ति। कुसुमैः एव खलु मालिका बध्यते। एषा मालिका कथं निबद्धा इति चेत् कीर्तिकुसुमौघैः निबद्धा, पुनः दृढगुणबद्ध। गुणः नाम गुणः, so one meaning that we know of guna is a fine quality. गुणः सद्गुणः, सद्गुणाः। गुणस्य अपरः अर्थः तन्तुः इति। मालिका निर्माणार्थं तन्तुः अपेक्षते खलु। अत्रापि अस्य राज्ञः गुणैः बद्धा।
कीर्तिकुसुम गुणेन कीर्तिकुसुमैः बद्धा नवमालिका इव एषा राजलक्ष्मीः वर्तते इति राजलक्ष्म्याः वर्णनं क्रियते। अस्माकं प्रधानं लक्ष्यं तु वृत्तस्य लक्षण अवगमनम् एव। तदपि सम्यक् कृतमिति मन्ये। धवलयशुंशुकेन परिवीता सकलजनानुरागघुसृणाक्ता दृढगुणबद्धकीर्तिकुसुमौघैस्तव नवमालिकेव नृपलक्ष्मीः। अग्रिमा प्रभाति अग्रिमं वृत्तम्। स्वरशरविरतिर्ननौ प्रभा स्वरशरविरतिर्ननौ प्रभा प्रमुदितवदना इति वृत्तं यदा मया पाठितं तदानीमेव मयोक्तं यत् शिशुपालवधे मया यदा तस्य श्लोकस्य कः अर्थः इति पठितुम् अहं शिशुपालवधस्य व्याख्यानं दृष्टवती। तत्र मल्लिनाथेन प्रमुदितवदना यद्यपि वृत्तरत्नाकरे प्रमुदितवदनायाः उदाहरणरूपेणैव एषः श्लोकः दत्तः आसीत्, तथापि मल्लिनाथेन अस्य शिशुपालवधस्य व्याख्यानसन्दर्भे अस्याः नाम प्रभा इति दत्ता आसीत् इति मया कक्ष्यायाम् उक्तमिति मन्ये। वृत्तरत्नाकरे एव प्रभा इति वृत्तमपि आयात्येव। स्वरशरविरतिर्ननौ रौ प्रभा प्रभायाः प्रमुदितवदनायाः च लक्षणे समाने एव भवतः, तत्र भेदः एव नास्ति। प्रमुदितवदनायाः एव अपरं नाम प्रभा इति अस्माभिः समीचीनतया स्वीकर्तुं शक्यते, तत्र कोऽपि दोषः नास्ति। प्रमुदितवदना अस्माभिः पूर्वमेव पठिता इति कृत्वा अग्रे सरामः। भवति न जावथ मालती जरौ भवति न जावथ मालती जरौ मालती इति वृत्तं। सप्तभिः पञ्चभिश्च यदिः सप्ताक्षराणाम् अनन्तरं विरामः, पादस्यान्ते विरामः। इह कलयाच्युत केलिकानन मधुर रस कानन मधुरस सौरभ सारलोलुपः क्षम्यतां केलिकानन मधुरस सौरभ सारलोलुपः कुसुमकृतस्मित चारु विभ्रमामलिरपि चुम्बति मालतीं मुहुः। इह कलयाच्युत केलिकानन मधुरस सौरभ सारलोलुपः कुसुमकृतस्मित चारु विभ्रमामलिरपि चुम्बति मालतीं मुहुः। किं लक्षणं? नजौ अथ मालती जरौ। नजौ जरौ नाम नगणः जगणः, जगणः रगणः, अन्ते एकः रगणः भवति, मध्ये जगणद्वयं भवति। कथं पश्यामः? इह क सर्वलघुः नगणः, लयाच्यु मध्यगुरुः जगणः, तकेलि मध्यगुरुः जः, कानन मध्यलघुः अस्मात् रगणः। नजौ जरौ नाम मध्ये जगणद्वयम्, आदौ एकः नगणः, अन्ते एकः रगणः इत्येव अत्र क्रमः। कः अर्थः श्लोकस्य? अलिः मालतीं मुहुः चुम्बति। मालती नाम लता। कीदृशी लता? मालती नाम जाती कुसुमम् अस्ति खलु, जाती कुसुमलता, तस्याः एव मालती इत्यपरं नाम। अलिः नाम भ्रमरः, भ्रमरः मालतीं मुहुः पुनः पुनः चुम्बति इति वर्णनं वर्तते। कं प्रति उच्यते?
हे अच्युत इति कृष्णं प्रति कापि वदति वा कोऽपि वदति कोऽपि इह कलय नाम अत्र अवलोकय हे अच्युत हे कृष्ण इह अवलोकय एकवारम् अत्र पश्य इति कोऽपि कृष्णम् आह्वयन् वदति किं वदति केलिकानन मधुरस सौरभ सारलोलुपः अलिः कोऽपि भ्रमरः मधुरस सौरभ सारलोलुपः अस्ति मधुरसस्य सौरभेण आकृष्टः मधु पातुं लोलुपः नाम लालसा युक्तः वर्तते तादृशः मधुलुब्धः मधुनः सौरभेण आकृष्टः कोऽपि लुब्धः मधुपः अलिः वर्तते सः पुनः पुनः मालतीं मुहुः चुम्बति हे कृष्ण इदं पश्य इति कृष्णं प्रति वदति कुसुम कृतस्मित चारु विभ्रमां मालतीं सा मालती कथं वर्तते मालती एका लता वर्तते तत्र कुसुम कृतस्मित चारु विभ्रमा सा मालती समीचीनतया राजते बहु सुन्दरी अस्ति मालत्याः दर्शनेन एव मनसि आनन्दः आयाति चारुविभ्रमा चारुविलासिनी वर्तते एषा मालती कथं यथा एका नारी मन्दहासेन विलासं जनयति विलासं करोति तथैव एषा मालती लता अपि कुसुमकृतस्मित तस्याः कुसुमान्येव तस्याः स्मितरूपेण वर्तन्ते तस्याः कुसुमानां माध्यमेन सा हसति एषा मालती तादृशीं मालतीं पश्यन् अलिः पुनः पुनः तां चुम्बति इति प्रकृतेः वर्णनरूपेण अस्ति श्लोकोऽयं मालती इति वृत्तस्य नामापि अत्र सम्यक् निबद्धम् अग्रिमम् अभिनवतामरसं न जजाद्यः अभिनवतामरसं न जजाद्यः अभिनवतामरसं न जजाद्यः नाम नगणः जगणः जगणः अन्ते एकः यगणः मालती समानमेव इदमपि वृत्तम् कुतः मालत्यामपि आदौ ये त्रयः गणाः आयान्ति ते कथं भवन्ति नगण जगण जगणाः एव भवन्ति परन्तु मालत्याम् अन्ते एकः रगणः भवति कानन लोलुप विभ्रमा सर्वे रगणाः अन्ते परन्तु अत्र अभिनवतामरसे अन्ते यगणः भवति इत्येव भेदः आदौ त्रयः गणाः ये आयान्ति ते समानाः एव अभिनवतामरसम् इह कलयाच्युतके समानमेव इह कलयाच्युतकेलि अभिनवतामरसं मलायाः इति अत्र यगणः आयाति परन्तु तत्र रगणः आसीत् इत्येव भेदः अभिनवतामरसं कमलायाः करयुगवासमितं मृदुलायाः अहिपतितल्पगतं स्मरता तं मदयति कामकलाकलनार्थम् अत्र वृत्तस्य नाम कुत्र अस्ति अभिनवतामरसम् इत्यादावेव अस्ति अभिनवतामरसम् इति वृत्तस्य नाम कमलायाः मृदुलायाः कमला लक्ष्मीः सा कीदृशी वर्तते सा मृदुला वर्तते तादृश्याः मृदुलायाः कमलायाः करयुगवासमितम् अभिनवतामरसम् नाम अभिनव नूतन रक्तपद्मम् इत्यर्थः रक्तवर्णपद्मस्य तामरसम् इति नाम अस्ति साहित्ये तामरसम् इत्यनेन
रक्तवर्णं पद्मं सूच्यते। तादृशम् अभिनवतामरसमेव लक्ष्म्याः वासस्थलं खलु। तत् अभिनवतामरसं किं करोति? अहिपतितल्पगतं स्मरतातम्। अहिपतितल्पगतम्, अहिपतितल्पगतः, अहिपतिः एव यस्य तल्पः, तल्पः नाम शय्या। कस्य शय्या? अहिपतिः नाम शेषः, अनन्तः शेषः, सः एव खलु विष्णोः शय्या भवति। अहिपतेः तल्पे गतः विष्णुः, तादृशं विष्णुं सः पुनः कीदृशः? स्मरतातः, स्मरस्य तातः, मन्मथजनकः खलु विष्णुः। तादृशम् अहिपतितल्पगतं स्मरतातं कामकलनार्थं मदयति एतत् तामरसम्। एतत् अभिनवतामरसं लक्ष्म्याः वासस्थलरूपेण विद्यमानम् एतत् तामरसं विष्णुं मदयति, उन्मादयति, कामकलनार्थं मदयति, रतिलीलार्थं प्रेरयति इत्यर्थः। मदयति कामकलनार्थं किम्? अभिनवतामरसं मदयति। कं मदयति? अहिपतितल्पगतं स्मरतातं मदयति इत्यर्थः। तुरगरसयतिर्नौ ततौ गः क्षमा, तुरगरसयतिर्नौ ततौ गः क्षमा। क्षमा इति अग्रिमं वृत्तम्। तुरगैः, तुरगाः सूर्यस्य अश्वाः सप्त भवन्ति, तस्मात् सप्ताक्षराणाम् अनन्तरम् एकः विरामः। पुनः पादस्य अन्ते षडक्षराणाम् अनन्तरं रसैः, रसाः षट्, पादस्य अन्ते विरामः। क्षम्यतां, वयमिदानीं जगती जातिः समाप्ता। अभिनवतामरसमेव जगती जात्यन्तर्गतम् अन्तिमं वृत्तम्। इदानीं वयम् अतिजगत्यां प्रवेशं कुर्मः। अतिजगति त्रयोदशाक्षरा वृत्तिः भवति। अतिजगति नाम एकस्मिन् पादे 13 अक्षराणि भवन्ति अतिजगत्यां। तस्यां प्रथमा इदम् एषा क्षमा, प्रथमं वृत्तं तस्य नाम क्षमा इति। तुरगैः सप्तभिः रसैः षड्भिश्च यतिः नाम सप्तभिः षड्भिश्च अक्षरैः विरामः। उदाहरणं पश्यामः। अनिशमधिमनश्चित्कलाचिन्तने स्वमपि परशिवं भावयन्मज्जति, सरचयितुमलं भावनामात्रतो जगदिदमखिलं तत्पुरः क्षमा। अनिशमधिमनश्चित्कलाचिन्तने स्वमपि परशिवं भावयन्मज्जति, सरचयितुमलं भावनामात्रतो जगदिदमखिलं तत्पुरः क्षमा। क्षमा इति वृत्तस्य नाम। किं लक्षणमासीत्? आनीशा माधीमा इति प्रथम षट् अक्षराणि सर्वाणि लघूनि, तस्मात् आदौ नगणद्वयं भवति अत्र। पुनः नश्चित्क इति अन्तलघुः। कः अन्तलघुः? तगणः एव अन्तलघुः, तस्मात् नगणद्वयम् एकः तगणः, पुनः एकः तगणः अन्तलघुः। लाचिन्त तगणः अन्तलघु। ने इत्येकः गुरुः। लक्षणं पश्यामः। ततौ गः क्षमा, क्षम्यतां, नौ ततौ गः क्षमा। नौ इत्यनेन नगणद्वयं बोध्यते, ततौ इत्यनेन तगणद्वयं बोध्यते। अन्ते एकः वर्णः शिष्यते खलु, यतोहि अत्र 13 अक्षराणि भवन्ति एकस्मिन् पादे। 4 गणाः, 4 गणेषु
द्वादश अक्षराणि भवन्ति अन्ते एकः वर्णः शिष्यते सः गुरुः स्यात् अस्मिन् वृत्ते सः गुरुः स्यात् इति नियमः तस्मात् नगणद्वयं ततः तगणद्वयम् अन्ते गुरुः इत्येव अस्य लक्षणम् अन्वेति खलु अनिशमधिमनश्चित् कला चिन्तने स्वमपि परशिवं भावयन्मज्जति सरचयितुमलं भावनामात्रतो जगदिदमखिलं तत्पुरः कक्षमा कः अर्थः भावनामात्रतः इदम् अखिलं जगत् रचयितुं सः अलम् सः एकः इदम् अखिलमपि जगत् भावनामात्रतः नाम संकल्पमात्रतः समस्तमपि जगत् जगतः सृष्ट्यर्थम् एकः ईश्वरः अलम् तेन अलम् अन्यस्य अपेक्षा नास्ति तस्य संकल्पबलेन एतत् सर्वम् ईश्वरः करोति तस्य पुरतः का क्षमा एतादृशं कार्यं कर्तुं कः क्षमा नाम कः प्रभवति कस्य क्षमता अस्ति कस्य सामर्थ्यम् अस्ति इति प्रश्नः अत्र कः समयः मया किं चिन्तितम् इति चेत् अस्तु वयम् अपरम् एकं वृत्तं पठामः ततः मया कानिचन श्लोकाः अस्तु अहं पाठयामि ततः वयं नूतनानि पद्यानि पठित्वा तस्य किं वृत्तम् इति तत्र वयं विवेचनं कुर्मः एतावत् पर्यन्तं यानि वृत्तानि अस्माभिः अधीतानि किञ्चित् तेषां पुनस्मारणरूपेण नूतनानि पद्यानि पश्यामः परन्तु प्रथमं वयं प्रहर्षिणीं पश्यामः ततः तत्र गच्छामः यतोहि समयः अस्ति एव अस्तु म्नौज्रौगः त्रिदशयतिः प्रहर्षिणीयम् म्नौर्जौगः त्रिदशयतिः प्रहर्षिणीयम् इयं प्रहर्षिणी त्रिदशयतिः नाम त्रिभिः दशभिश्च यतिः भवति म्नौ नाम मगणनगणौ ऋजौ नाम रगणजगणौ इत्येव अत्र क्रमः उदाहरणं पश्यामः प्रहर्षिणी एषा प्रसिद्धा एव तत्र तत्र साहित्ये अस्याः प्रयोगः दृश्यते उत्तुङ्गस्तनकलशद्वयोन्नताङ्गी लोलाक्षी विपुलनितम्बशालिनी च बिम्बोष्ठी नववरमुष्टिमेयमध्या सा नारी भवति मनः प्रहर्षिणीति म्नौ नाम मगणनगणौ अत्र स्तः सर्वगुरुः मगणः लोलाक्षी विपुल नगणः सर्वलघुः नगणः ततः मध्यगुरुः जगणः नितम्ब शालिनी रगणः मध्यलघुः रगणः अन्ते एकः गुरुः कः अर्थः श्लोकस्य सा नारी भवति मनः प्रहर्षिणी कीदृशी नारी मनः प्रहर्षिणी भवति मनसः आनन्ददायिनी वर्तते कीदृशी सा उत्तुङ्गस्तनकलशद्वयोन्नताङ्गी उन्नत कुचयुगला नारी उत्तुङ्गस्तनकलशद्वयोन्नताङ्गी तेन उन्नताङ्गी अस्ति लोलाक्षी विपुलनितम्बशालिनी नाम तस्य नितम्ब प्रदेशः विशालः विशालनितम्बशालिनी बिम्बोष्ठी नाम बिम्बफलवत् यस्याः ओष्ठौ भवतः सा बिम्बोष्ठी नववरमुष्टिमेयमध्या वरस्य मुष्टेः परिमाणं यद्भवति तदेव अस्याः मध्यस्य परिमाणं स्यात् तादृशी नववरमुष्टिमेयमध्या सा नारी सर्वेषां मनः प्रहर्षिणी इति तस्याः लक्षणम्
अपरमुदाहरणं मया अयं श्लोकः उत्तररामचरिते अस्ति, प्रहर्षिण्यां रचितः। तत्कालं प्रियजनविप्रयोगजन्मातीव्रोऽपि प्रतिकृतिवाञ्छया विसोढः दुःखाग्निर्मनसि पुनर्विपच्यमानो हृन्मर्मव्रण इव वेदनां करोति। सुन्दरः श्लोकः। रामस्य हृदयतापं वर्णयति भवभूतिः अनेन श्लोकेन। प्रहर्षिण्यां रचितः। लक्षणसमन्वयं वयं कुर्मः वा? तीव्रोऽपि अगणः, प्रतिकृ नगणः, तीवाञ्छ जगणः, याविसो रगणः, ढः अन्ते एकः गुरुः। कः अर्थः? उत्तररामचरिते कुत्र आयाति अयं श्लोकः इति विस्मृतवती, परन्तु रामः स्वशोकं प्रकटयति। सः किं वदति? प्रियजन विप्रयोग जन्मा प्रतिकृतिवाञ्छया विसोढः दुःखाग्निः। एकवारम् अहं यदा तत्र सीतावियोगेन यदा अहं दण्डकारण्ये यदा सीतां रावणं हृतवान् तदानीमपि सीता विप्रयोगेन मम दुःखम् आसीत्, मम महान् शोकः आसीत्। परन्तु तत् सः शोकः यः आसीत्, अहं कथमपि तं शोकं मया सः सोढः कुतः सोढः नाम प्रतिकृतिवाञ्छया कथमपि रावणं हत्वा अहं प्रतिकृतिः नाम प्रतीकारः कथमपि तस्य हननं कार्यम् इति मम मनसि दृढा वाञ्छा आसीत्। प्रतिकृतिवाञ्छया सः शोकः दुःखाग्निः अग्निः इव यद्यपि मां सः शोकः अपीडयत् तथापि सः शोकः मया विसोढः, परन्तु मनसि पुनः विपच्यमानः इदानीं मया पुनः एषा त्यक्तव्या इति यदा अहं चिन्तयामि तदानीं सः एव शोकः, सः एव दुःखरूप अग्निः पुनः मम मानसं दहति। कथं वेदनां करोति? हृन्मर्म व्रण इव वेदनां करोति। हृदये सञ्जातः व्रणः इव मां पीडां जनयति। पुनः अयं शोकः मम मानसं पीडयति, तापयति इति सः वर्णयति। प्रहर्षिण्याम् अस्ति। इदानीं वयं किं कुर्मः? श्लोकः दृश्यते इति मन्ये। किं वृत्तं स्यात्? चिन्तयतु। हैंड रेज करोतु, अहम् अनम्यूट करिष्यामि प्लीज। So if you know if you can guess the meter, I'm not going to read it. I would like you to read and raise the hand. I hope the verse is visible to you. So if you can figure out the meter. Shankari Bhagini, namaste. नमस्ते महोदये, अहं चिन्तयामि रथोत्तदा इति। रथोद्धता। एकवारं पठतु, पठित्वा वदतु किमर्थम् एवं भवती चिन्तयति। तत्र लक्षणसमन्वयं कृत्वा भवती वदतु। जीवयन्निव रसाद्वसश्रमस्वेदबिन्दुरधिकण्ठमर्प्यताम् बाहुरैन्दवमयूखचुम्बितस्यन्दि चन्द्रमणिहार विभ्रमः रानराविह रथोद्धता। रथोद्धतायाः उदाहरणरूपेण अस्माभिः किं पद्यमधीतम्? किमस्ति? आञ्जनेयस्य श्लोकः। पाटलाननं काञ्चनाद्रिकमनीय विग्रहं बाहुरैन्दवमयूखचुम्बित रथोद्धता एव समीचीनं। जीवयन्
मध्य लघुः रागणः इव नीव स तत्र नगणः साद् व स रान्न रगणः पुनः श्रम रान्नर रानर रगणः विह रथोद्धता रथोद्धता लघु लघु अन्ते एकः लघुः ततः गुरुः अपेक्षते श्रा इति लघुरेव रान्नरावितर रथोद्धता लगौ आम् समीचीनं भगिनि धन्यवादाः साधु वा महोदय साधु साधु धन्यवादाः महोदय अहं प्रयत्नं करोमि इति इदानीं मया तु बहूनि नामानि तु विस्मृतानि वीची वात वीची वा सर्वगुरु अस्ति सर्वगुरुः तैः गुरु शीक अन्तिमलघु अस्ति तत्र रक्षोद मध्ये नो आरम्भे एव रक् रक् तत्र गुरु अस्ति गुरु महोदय किञ्चित् तिष्ठतु तत्र अन्ये सन्ति तस्मादहं किञ्चित् तिष्ठतु अस्तु पार्वती भगिनी शालिनी वा महोदय शालिनी एकवारं भवती पठतु श्लोकं पठतु तत्र लक्षणसमन्वयमपि करोतु भगिनि वीचिवातैशिखरक्षोदशीतै राकर्षद्भिः पद्मकिञ्जल्कद्गन्धान् मोहे मोहे रामभद्रस्य जीवं स्वैरं प्रेरितैस्तर्पयेति तत्र वीची वा इति मगणः तैः शीक इति तगणः पुनः रक्षोद करक्षो इति न रक्षो पुनः वदामि वीची वा इति मगणः पुनः तैः शीक इति तगणः रक्षोद इति पुनः तगणः अन्ते गुरुद्वयम् शालिन्याः उदाहरणरूपेण कः श्लोकः अधीतः एकं शास्त्रं देवकी पुत्र गीतम् समीचीनं भगिनि धन्यवादाः शालिनी एव धन्यवादाः